शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये अगजानन पद्मार्गं गजाननमहर्निशम् अनेकदन्तं भक्तानां एकदन्तमुपास्महे गुरुर्ब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। पद्मपत्र विशालाक्षी पद्मकेसरि वर्णनि नित्यं पद्मालयां देवी सा मां पातु सरस्वती। भगवती भारती पूर्णेन्दुबिम्बानना। ॐ श्री महागणाधिपतये नमः। ॐ श्री गुरुभ्यो नमः। ॐ श्री सरस्वत्यै नमः। ज्ञानानन्दमयं देवं निर्मलं स्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। नारायणसमारम्भं शङ्कराचार्यमध्यमम् अस्मदाचार्यपर्यन्तं वन्दे गुरुपरम्पराम्। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव त्वमेव सर्वं मम देव देव। सर्वमङ्गल आपदामपहर्तारं धातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते। जय नारायणि नमोऽस्तुते। ॐ यत्र योगीश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूति ध्रुवा नीतिर्मतिर्मम। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। ॐ आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रशनिभ्यश्च राहवे केतवे नमः। सर्वदेवतలకు నమస్కారములు సమస్త ఋషులకు నమస్కారములు సకల చరాచర సృష్టికి నమస్కారములు మాతా పితరులకు నమస్కారములు। ఏదేశో మరిదోదేన బ్రహ్మ కర్మ సమారతే। ఇట్లా ప్రాణాయామం। ఓం భూః ఓం భువః ఓం స్వః ఓం మహః ఓం జనః ఓం తపః ఓం పురుషస్య ఓం తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో న ప్రచోదయాత్। మా పూజ్యోతిర్సోమతం బ్రహ్మ భూర్భువస్సుః।
विष्णुरागाय प्रवर्तमानस्य आद्य ब्रह्मणः द्वितीयतरार्थे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भारतखण्डे मेरोर्दक्षिण दिग्भागे श्रीशैलस्य ईशान्यप्रदेशे कृष्णा गोदावरोन्मध्यप्रदेशे स्वगृहे समस्तदेवतागुरुब्राह्मण हरिहरसन्निधौ अस्मिन् वर्तमानेन व्यावहारिकचान्द्रमानेन श्रीसुभद्वत्नाम संवत्सरे दक्षिणायने आश्वीजमासे कृष्णपक्षे षष्ठी सप्तमी तिथौ मृगशिरा नक्षत्र शनिवारं शुभवासरे शुभनक्षत्रे शुभयोगे शुभकरणे एवं गुणविशेषण विशिष्टायां शुभतिथौ श्रीमान् श्रीमतः अहभवन ब्रह्मऋषि गोत्रोद्भवस्य त्रिविक्रमराव नामधेयस्य नागमल्लेश्वरी भार्य नागमल्लेश्वरी नामधेयस्य कुमार मोहनकृष्ण नामधेयस्य बैडारी गोत्रोद्भवस्य प्रसाद नामधेयस्य धर्मपत्नी जयंती नामधेयस्य श्री भरद्वाज पुष्पकल्प ब्रह्मऋषि गोत्रोद्भवस्य सह कुटुंबानां क्षेम स्थैर्य धैर्य विजय अभय आयु आरोग्य ऐश्वर्याभिवृद्ध्यर्थं वेद संप्रदायाभिवृद्ध्यर्थं मनोवाञ्छाभिवृद्ध्यर्थं इष्टकाम्यार्थसिद्ध्यर्थं धन कनक वस्तुवाहनसिद्ध्यर्थं पुत्रपौत्राभिवृद्ध्यर्थं लोककल्याणार्थं जीवन्मुक्ति प्राप्त्यर्थं लोककल्याणार्थं धर्मार्थ काममोक्ष चतुर्विध फल पुरुषार्थसिद्ध्यर्थं ममोपार्थ समस्त दुर्दक्षयद्वारा श्री परमेश्वरमुद्दिश्य श्री परमेश्वर प्रीत्यर्थं संभविति देवः संभविता नियमेन संभविता प्राकारेण यावत् शक्ति ज्ञान आवाहनादि समस्त षोडशोपचार पूजां करिष्ये तदग्नोर्विघ्नेन परिसमाप्त्यर्थं श्री महागणाधिपति पूजां करिष्ये गोविंदेति सदा स्नानं गोविंदेति सदा जपं गोविंदेति सदा ध्यानं सदा कीर्तनं पुंडरीकाक्ष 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 स्थिरो भव वरदो भव सुमुखो भव सुप्रसन्नो भव स्थिरासनं कुरु सरस्वती नमः पादयोगार्जुन समर्पयामि प्लेट పెట్టించి నేను ఇక్కడ చేయండి हरिद्राचूर्णं समर्पयामि पुष्पैः पूजयामि अष्टोत्तरं समर्पयामि विघ्नराजाय नमः गौरीपुत्राय नमः गणेश्वराय नमः स्कन्दाग्रजाय नमः ओम स्कन्दाग्रजाय नमः अव्याय
विजयप्रियाय नमः अग्निगर्भचिदे नमः इंद्रश्रीप्रदाय नमः वाणीप्रदाय नमः ओम अव्याय नमः सर्वसिद्धिदाय नमः सर्वतनाय नमः सर्वरीप्रियाय नमः सर्वात्मकाय नमः सृष्टिकर्ताय नमः देवानेकार्चिताय नमः ओम शिवाय नमः शुद्धाय नमः बुद्धिप्रदाय नमः शांताय नमः ब्रह्मचारिणे नमः गजाननाय नमः मुनिस्तु द्वैमातुराय नमः मुनिस्तुत्याय नमः भक्त विघ्न विनाशकाय नमः ओम एकदंताय नमः चतुर्बाहुवे नमः चतुराय नमः ओम शक्ति संयुताय नमः लंबोदराय नमः शूर्पकर्णाय नमः हरिब्रह्मविदे नमः उत्तमाय नमः कालाय नमः ग्रहपतये नमः ओम कामिने नमः सोम सूर्याग्निलोचनाय नमः पाशांकुशधराय नमः चंडाय नमः गुणातीताय नमः निरंजनाय नमः कल्मषाय नमः ओम स्वयं सिद्धाय नमः ओम सिद्धार्चित पदाम्बुजाय नमः बीजापुरफलासक्ताय नमः वरदाय नमः शाश्वताय नमः कृतिने नमः बीजप्रियाय नमः गदिने नमः जग्गिने नमः इक्षुचापकृते नमः श्रीरायणे नमः अजाय नमः उत्पलकराय नमः श्रीपते नमः स्तुतिहर्षिताय नमः कुलाद्रिवेदिने नमः जटिलाय नमः कलिकल्मषनाशनाय नमः चंद्रचूडामणये नमः पापहरणे नमः समाहिताय नमः चंद्रचूडामणये नमः कांताय नमः पापहरणे नमः समाहिताय नमः आश्रित श्रीकराय नमः सौम्याय नमः भक्तवांचिदायकाय नमः शांताय नमः कैवल्यसुखदाय नमः सच्चिदानंद विग्रहाय नमः ज्ञानिने नमः ओम दयायुताय नमः ओम दान्ताय नमः ओम ब्रह्मण्ये नमः ओम द्वेषविवर्जिताय नमः प्रमत्तदैत्यभेदाय नमः श्रीकंठाय नमः विविधेश्वराय नमः रमाचिताय स्थूलकंठाय नमः स्वयंकर्ताय नमः कामवशप्रियाय नमः हराय नमः स्थूलकंठाय नमः अग्निरे नमः ओम धीराय नमः वागीशाय नमः सिद्धिदाय नमः गौरवा बेल्वप्रियाय नमः अव्यक्तमुक्तये नमः अद्भुतमुते नमः स्तोत्रशतनाम स्तोत्रं समर्पयामि ओम धूपमाग्रापयामि ओम ज्ञेश्वरस्वामी कड्डिलु धूपमाग्रापयामि ओम दीपं दर्शयामि ओम दीपं दर्शयामि ओम दीपानन्तरं नैवेद्यं निवेदनं समर्पयामि कोपरिकाय ओम प्राणाय स्वाहा प्राणाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा मध्ये मध्ये पानीयं समर्पयामि हस्तौ प्रक्षालयामि पादौ प्रक्षालयामि शुद्धाचमनीयं समर्पयामि ताम्बूलं निवेदनं समर्पयामि ताम्बूलानन्तरं कर्पूरनीराजनं समर्पयामि सूर्यकोटिसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा ओम मंगलम कुरुक्षेत्रे रणक्षोणी विहारिणी पार्थसारथिरूपाय गीताचार्याय मंगलम मंगलम वेदवेद्याय मेघश्यामलमूर्ते पुंसामोहनरूपाय पुण्यश्लोकाय मंगलम सपरिवार समेतं स्थिरो भव वरदो भव सुमुखो भव सुप्रसन्नो भव स्थिरासनं कुरु ध्यायामि आवाहयामि नवरत्नखचितहेम सिंहासनं समर्पयामि परमेश्वरी देव्यै नमः समर्पयामि मुखे आचमनीयं समर्पयामि परमात्मा परमेश्वरी देव्यै नमः पंचामृताभिषेकं समर्पयामि नारिकेलजलस्नानं समर्पयामि स्नानानन्तरं शुद्धाचमनीयं समर्पयामि ओम परमात्मा परमेश्वरी ओम यज्ञोपवीतानन्तरम् अक्षितान् समर्पयामि ओम श्रीगन्धं धारयामि परमात्मा परमेश्वरी देव्यै नमः हरिद्रचूर्णं समर्पयामि
समर्पयामि कुङ्कुमान् समर्पयामि अक्षितान् समर्पयामि पुष्पैः पूजयामि कौस्तुभधराय नमः ॐ यशोदावत्सलाय नमः ओम हरे नमः ओम चतुर्भुजात्तचक्रासि गदा शङ्खाम्बुयोगिने नमः ओम कोटिसूर्य समप्रभाय नमः ओम इलावतये नमः ओम परञ्ज्योतिषे नमः ओम यादवेन्द्राय नमः ओम कामजनकाय नमः ओम कञ्जलोचनाय नमः ओम मधुग्ने नमः ओम मधुरानादाय नमः ओम द्वारकानायकाय नमः ओम बलिने नमः ओम वृन्दावनान्तरसंस्कारिणे नमः ओम तुलसीदामभूषणाय नमः ओम स्यवन्तकमणिहत्रे नमः ओम नरनारायणात्मकाय नमः ओम कुब्जा कृष्णाम्बरधराय नमः ओम मायाविक्रूरवरदाय नमः ओम विश्वरूपप्रदर्शकाय नमः ओम सत्यवाचये नमः ओम सत्यसङ्कल्पाय नमः ओम सत्यभामारकाय नमः ओम जैने नमः ओम सुभद्रापूर्वजाय नमः ओम विष्णवे नमः भीष्म मुक्ति प्रदायकाय वासुदेवाय नमः अच्युताय नमः अधोक्षजाय नमः ओम जनार्दनाय नमः उपेन्द्राय नमः हरये नमः ओम श्री कृष्णाय नमः ओम ब्रह्म विद्यायै नमः ओम चिदानस्तायै नमः ओम भवज्ञै नमः ओम भैनासिन्यै नमः ओम वेदत्रयात्मकायै नमः ओम अनंतायै नमः ओम तत्त्वार्थज्ञानमञ्जर्यै नमः ओम व्याससङ्ग्रथितायै नमः ओम पोतायै नमः ओम संसारमलमोचन्यै नमः హృదయ కమలమందు వసింపజేసితి పరమాత్ముని మానసమున ధ్యాని మొలక వెన్ను ओम भूर्भुवस्सुः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् ओम ज्योतिरसंवृतं ब्रह्म भूर्भुवस्सुः प्राणाय स्वाहा अपानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा मध्ये मध्ये पानीयं समर्पयामि हस्तौ प्रक्षालयामि पादौ प्रक्षालयामि शुद्धाचमनीयं समर्पयामि ओम परमात्मा परमेश्वर नैवेद्यं निवेदन समर्पयामि ताम्बूलं समर्पयामि ताम्बूलानन्तरं कर्पूर नीराजनं समर्पयामि दीपाराधन చేసితి పరమాత్ముని మానసమున ధ్యానించితి నా హృదయ కమలమందు వసింపజేసితి ఓం మంగళం కౌసలేంద్రాయ మహనీయ గుణాత్మనే చక్రవర్తి తనూజాయ సార్వభౌమాయ మంగళం మంగళం వేదవేద్యాయ మేఘశ్యామలమూర్తయే అమృత కలశ విద్యాం జ్ఞానముద్రాం కరాగ్రే దగతమురగలక్ష్యం చంద్రచూడం త్రినేత్రం విధృత వివిధ భూషం దక్షిణామూర్తిమీడే ఓం ముద్రాం భద్రార్ధధాత్రిం సబలసుహరిణిం బాహుభిర్బాహుమేకం ధ్యాన్వాసక్తం దదానో భుజగభియ సమబద్ధకక్షో వటాదః ఆసీన చంద్రకండ ప్రతిఘటిత జటాక్షీర గౌరస్త్రినేత్రో దధ్యాదాద్య సురాధ్యై
भवो नः। ॐ भस्मव्या पाण्डुरङ्ग शशिशकलधरो ज्ञानमुद्राक्षमाला वीणा पुस्तैर्विराजत्करकमलधरो योगपट्टाभिरामः। व्याख्यापीठे निषण्णो मुनिवरनिकरैः सेव्यमानः प्रसन्नः। सव्याळः कृत्तिवासः सततमवतु नो दक्षिणामूर्तिरीशः। ॐ वीणाकरैः पुस्तकमक्षमालां बिभ्राणमभ्राभगलं वराढ्यं फणीन्द्रकक्ष्यं मुनिभिः सुखाद्यैः सेव्यं वरादः कृतमीडमीडे। ॐ मुद्रा पुस्तकमग्निनागविलसः बाहुं प्रसन्नाननं मुक्ताहारविभूषणं शशिकलाभासकिरीटोज्ज्वलम् अज्ञानापहमादिमादिमगिरामर्धं भवानीपतिं न्यग्रोधान्तनिवासिनं परगुरुं ध्यायाम्यभीष्टार्थये। ॐ योगीन्द्रहृदयाम्बोजनिषण्णमपवर्गदं नमामि दक्षिणामूर्तिं प्रणवात्मस्वरूपिणम्। पद्मचण्डमार्ताण्डमूर्तये बादरायण संज्ञाय मुनये शिववेस्मने। ॐ नारायणं नमस्कृत्य
तं सूर्यं प्रणमाम्यहम् श्रीविष्णुं जगतां नाथं ज्ञानविज्ञानमोक्षदं महापापहरं देवं तं सूर्यं प्रणमाम्यहम् सूर्याष्टकं पठे नित्यं ग्रहपीडाप्रणाशनम् अपुत्रो लभते पुत्रं दरिद्रो धनवान् भवेत् अनिशं मधुपानं च यः करोति रवेद्रिने सप्तजन्म भवेद् रोगी जन्म जन्म दरिद्रता श्रीतैलमधुमांसानि सज्जते रवेद्रिने न व्याधिशोकदारिद्र्यं सूर्यलोकं स गच्छति इति श्रीशिवप्रोक्तं सूर्याष्टकं समर्पयामि। ॐ श्रीकृष्ण परब्रह्मणे नमः। ॐ संसारसागरं घोरं तर्तुमिच्छति यो नरः गीतानावं समासाद्य पारं याति सुखेन सह। ॐ गीताकल्पतरुं भजे भगवता कृष्णेन संप्रोपितं वेदव्यासविवर्जितं श्रुतिशिरोबीजं प्रबोधाङ्कुरम् नानाशास्त्ररहस्यशाकमरदीक्षान्तिप्रवालाङ्कितं कृष्णाङ्घ्रिद्वयभक्तिपुष्पसुरभिं मोक्षप्रदं ज्ञानिनाम्। ॐ कृष्णं कमलपत्राक्षं पुण्यश्रवणकीर्तनं वासुदेवं जगद्योनिं नौमि नारायणं हरिम्। ॐ पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रहीतां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अहं भक्त्वामनुसन्धामि भगवद्गीते भगवद्वेषिणीम्। ॐ मलनिर्मोचनं पुंसां जलस्नानं दिने दिने सकृद्गीताम्बसि स्नानं संसारमलमोचनम्। ॐ नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। अनन्यासमु ॐ अस्य श्रीभगवद्गीताशास्त्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप्छन्दः श्रीकृष्णपरमात्मा देवता अशोचानन्वशोचस्त्वमिति बीजं सर्वधर्मान् परित्यज्य मामेकं शरणं व्रजेति शक्तिः। अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचैति कीलकम् मच्चित्त सर्वदुर्गाणि मत्प्रसादात् करिष्यसीति कवचम्। किरीटिनं गदिनं चक्रहस्तमित्यस्त्रम् अनादिमध्यान्तमनन्तवीर्यमिति ज्ञानम्। ज्ञानयज्ञेन भगवता राधनार्थे श्रीकृष्णपरमात्मा प्रीत्यर्थे गीतापारायणे जपे नियोगः। मामकाः पाण्डवा चैव किमकुर्वत सञ्जय
भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षं कुरु वृद्धः पितामहः सिंहनादं विनद्योच्चै शङ्खं दद्मौ प्रतापवान् ततः शङ्खाश्च वेल्यश्च प्रणवानकगोमुखाः सहसैवाभ्यहन्यन्ता सशब्दसुरोभवत् ततः चैतैर्यलैर्युक्ते महति स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदद्मतुः पाञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्जयः पौर्णं दद्मौ महाशङ्खं भीमकर्मावृकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः दुष्टद्युम्नो विराटश्च सात्यकिश्च पराजितः द्रुपदो द्रौपदेयश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः शङ्खान् दद्मौ पृथक् पृथक् सघोषो धार्तराष्ट्राणां हृदयानि व्यधारयत् नवश्च पृथिवीचैव तुमुलो व्यनुनादयन् अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पादे धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यमिदमाह महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयाम्येच्युत देवदेतानिरीक्षेऽहं योद्धुकामानवस्थितान् त्रैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे रोचमानः देशेऽहं ययेतेऽत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धेः संजय उवाच एवमुक्तो ऋषिकेशो गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखता सर्वेषां च महीक्षिताम् उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति तत्र पश्य स्थितान् पार्थ पितॄन् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा ससुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य कौन्तेयः कृपया परयाविष्टो विषीदन्निदमब्रवीत् अर्जुन उवाच दृष्टेऽहं स्वजनं कृष्णायुत्समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपदुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं संस्कृते हस्तात् चैव परिदह्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोऽनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामध्ये काङ्क्षितं नो राज्यं भोगा सुखानि च तैमेव स्थिता युद्धे प्राणां त्यक्त्वा धनानि च आचार्यः पुत्र तथैव च पितामहः मातुला ससुरा सम्बन्धिनस्तथा एतान् हन्तुमिच्छामि घ्नतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतो किं न मयि कृते निहत्य धार्तराष्ट्रान् का प्रीतिस्य जनार्दन पापमेवाश्रये तस्मान् हत्वैतानाकदायिनः तस्मान् वयं हन्तुं धार्तराष्ट्रान्
द्रोहे च पातकम् पदं न ज्ञेयमस्माभिः पापादस्मान् निवर्तितुम् कुलक्षय कृतं दोषं प्रपश्यन्ति कुलक्षये प्रणश्यन्ति कुलधर्मा सनातनाः धर्मे नष्टे कुलं कृष्णम् अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वाश्रेय जायते वर्णसङ्करः सङ्करो नरकायैव कुलज्ञानं कुलस्य च पतन्ति पितरो येषां लुप्तपिण्डोदकक्रियाः दोषैरैतैः कुलज्ञानं वर्णसङ्करकारकैः उत्स्याद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो भवतीत्यनुशुश्रुमा अहोमतमहत्पापं कर्तुं व्यवसिता वयं यद्राजसुखलोभेन हन्तुं स्वजनमुद्यताः यदि मामनतीकारः अशस्त्रं शस्त्रपाणयः धातराष्ट्ररणेनन्यो रणे क्षेमतरं भवेत् सञ्जय उवाच एवमुक्त्वार्जुनः सङ्ख्ये रथोपस्थ उपाविशत् विसृज्य सचरं चापं शोकसंविघ्नमानसः इति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः सर्वं श्रीकृष्णार्पणमस्तु ॐ श्रीकृष्णपरब्रह्मणे नमः श्रीमद्भगवद्गीता द्वितीयोऽध्यायः साङ्ख्ययोगः सञ्जय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणं विषीदमिदमिदं वाक्यम् उवाच मधुसूदनः श्रीभगवानुवाच कुतस्त्वाकस्य लभितं विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन क्रैव्यं नैतत्त्वयुपपद्यते क्षुद्रं हृदय दौर्बल्यं त्यक्तोत्तिष्ठ परन्तप अर्जुन उवाच कथं भीष्ममहं सङ्ख्ये द्रोणं च मधुसूदन विष्णुभिः प्रतियोत्स्यामि पूजाकवरिसूदन गुरुर्महत्त्वादि महानुभावान् श्रेयो भोक्तुं वैष्णवमिह लोके हत्वार्थकामांस्तु गुरूनिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान् न चैतन्यः कथनो गरीयो यद्वा जयेम यजमानो जयेयुः दोषोपहतः स्वभावः पृच्छामि त्वं धर्मसम्मूढचेताः यच्चेयसान्नित्यं दूरयमेशं स्यां प्रपन्नम् न हि प्रपश्यामि ममापनुद्यात् यच्चोकमुच्चोषणमिन्द्रियाणाम् अवाप्य भूमावसपत्नमृद्धं राज्यं सुराणामित्याधिपत्यं सञ्जय उवाच एवमुक्ता ऋषिकेशं गुडाकेशः परन्तपः प्रयोजयति गोविन्दं युक्ता तूष्णीं बभूवः तमुवाच ऋषिकेशः रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः श्रीभगवानुवाच असोचानन्वसोचस्वं प्रज्ञावादां च भाषसे गतासूनगतासूंश्च नानुशोचन्ति पण्डिताः न त्वेवाहं जातुनासं न त्वं मेरे जनाधिपाः न चैव न भविष्यामः सर्वे वयमतः परं देहिनोऽस्मिन् यथा देहे
विद्यते भावो नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्तः स्वनयोस्तत्त्वदर्शिभिः अविनाशि तु तद्विद्धि येन सर्वमिदं ततं विनाशमव्ययस्य न कश्चित् कर्तुमर्हति अन्तवन्त इमे देहा नित्यसोक्ता शरीरिणः अनाशिनो प्रमेयस्य तस्मात् युध्यस्व भारत नैनं वेत्ति हन्तारं यच्चैनं मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्यते न जायते म्रियते वा कदाचिन्नायं भूत्वा भविता वा शरीराणि विहाय जीर्णान्यानि संयाति नवानि देहि नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यासो न शोषयति मारुतः अच्छेद्योऽयमदाप्योऽयमर्थेद्यो शोष एव च नित्यः सर्वगतस्थाणुः अचलोऽयं सनातनः अव्यक्तोऽयमचिन्त्योऽयमभिकार्योऽयमुच्यते तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतं तदापि त्वं महाबाहो नैवं शोचितुमर्हसि जातस्य हि ध्रुवो मृत्यो ध्रुवं जन्म मृतस्य च तस्मात् परिहार्येन त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तरुणमेव तत्र का परिदेवना आश्चर्यवत् पश्यति कच्चिदेन आश्चर्यवद्वदति तदैव चान्यः आश्चर्यवच्चैनमन्यस्मृतोति श्रुत्वा येनं वेद न चैव कश्चित् देहि नित्यमवध्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि यदृच्छया सोपपन्नं स्वर्गद्वारमपावृतं सुखिनः क्षत्रियाः पार्था लभन्ते युद्धमीदृशम् अदते त्वमिमं धर्म्यं सङ्ग्रामं न करिष्यसि स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययां सम्भावितस्य चाकीर्तिः मरणादतिरिच्यते मया घृणादु परतं मन्यन्ते त्वं महारथाः येषां च त्वं महाको भूत्वा यास्यसि लाघवम् आवाच्य वादान् च बहून् मनुष्यन्ति तवाहिताः निर्नन्दस्रवसामध्यं ततो दुःखतरं नु किम् हतो वा प्राप्स्यसे स्वर्गं जित्वा वा भोक्ष्यसे महीम् तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि एषा ते विहिता साङ्ख्ये बुद्धि
माते संगोस्वकर्मणि योगस्थः कुरु कर्माणि संगं त्यक्त्वा धनञ्जय सिद्ध्या सिद्ध्यो समो भोगा समत्वं योग उच्यते दूरेण व्यवहारं कर्म बुद्धियोगः धनञ्जय बुद्धौ शरणमन्वित्य कृपणं फलहेतवः बुद्धियुक्तो जहातीह उभे सुकृतदुष्कृते तस्माद् योगाय युज्यस्व योगः कर्मसु कौशलं कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ताः तद्गच्छन्त्यनामयम् यथा ते मोहकलिलं बुद्धिर्व्यतिकरिष्यति तदा गन्तासि निर्वेदं श्रोतव्यस्य श्रुतस्य च श्रुतिभिः प्रतिपन्ना ते यदा स्थास्यति निश्चला समाधावचला बुद्धिः तदा योगमवाप्स्यसि अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्तस्य केशव स्थिरलीमिमासीत व्रजेत किं श्रीभगवानुवाच प्रजाः यदा कामान् सर्वान् पार्थमनोगतान् आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तदोच्यते ध्रुवेष्वान् बुद्धिनः भयक्रोधः वितर्विर्मुनिरुच्यते नाडिनन्दन्ति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा सम्मरते कायं पूर्णोपानीव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्ज्यं रसोऽप्यस्य परं दृष्ट्वा निवर्तते यततो पुरुषस्य विवर्जितः इन्द्रियाणि प्रमादीनि हरन्ति प्रसवं मनः तानि सर्वाणि संयम्य युक्त आसीत् मत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसः सङ्गस्तेषोपजायते सङ्गात् सञ्जायते कामः कामात् क्रोधो विजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् ज्ञाननाशो रागद्वेषवियुक्तैस्तु विषयानिन्द्रियैश्चरन् आत्मवैसेर्विधेयात्मा प्रसादमधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो यासो बुद्धिः पर्युपास्यते नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयतः शान्तिः अशान्तस्य कुतः सुखम् इन्द्रियाणां विचरतां यन्मनोनुविधीयते तदस्य हाति प्रज्ञा वायुर्नावसि तस्मादस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणि इन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता ज्ञानी च सर्वभूतानां तस्यां जागृति संयमी यस्यां जागृति भूतानि सा दिशा पश्यतो मुनेः पूर्वमाणप्रदिष्टं समुद्रमापः प्रविशन्ति यद्वर्तमायं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी विहाय कामान्यः सर्वान् पुमां चरति निःस्पृहः निर्मो निर्हङ्कारः स शान्तिमधिगच्छति एषा ब्राह्मी स्थिते पार्थ नैनं प्राप्य विमुह्यति स्थित्वा स्यामन्तकालेऽपि ब्रह्मनिर्वाणमुच्यति इति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे सांख्ययोगो नाम द्वितीयोऽध्यायः। सर्वं श्रीकृष्णार्पणमस्तु। बुद्धिर्जनार्दन तत्किं कर्मणि
तदेकं वद नित्यज्ञा येन श्रेयो महाप्नुयाम् श्रीभगवानुवाच लोकेऽस्मिन् विहिता निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां न कलाययास्ते मनसा स्मरन् इन्द्रियात्मा विद्याचारः स उच्यते यस्येन्द्रियाणि मनस्परं भावयन्तः श्रेयः परमार्थसाधिष्ठान् भोगान् विमो देवा दास्यन्ते यज्ञभाविताः तैर्दत्तान प्रदायेभ्यो यो भुङ्क्ते यज्ञशिष्टास्य नः सन्तो मुच्यन्ते सर्वकिल्बिषैः भुजन्ते ते पापाये पर्जन्यादन्न सम्भवः यज्ञात् भवति पर्जन्यो यज्ञः कर्म समुद्भवः कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षर समुद्भवं तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्तयति हयः अघोरिन्द्रियाणोऽहं पादसजीवति यस्मात् मरतिरेव स्यादात्मतृप्तश्च मानवः आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते नैव तस्य कृतेनार्धो नाकृतेनेह कश्चन न चास्य सर्वभूतेषु कश्चिदव्यवहार्यः तस्मादसक्तः सततं कार्यं कर्म समाचर असक्तो परमाप्नोति पुरुषः कर्मणैव हि संसिद्धिम् आश्रिता जनकादयः लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि यज्ञदाचरति श्रेष्ठः सत्तदेवेतरो जनः स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानवासमवाप्तव्यं वर्त एव च कर्मणि यदि अहं न वर्तेयं जातु कर्मण्यतन्द्रितः मम वर्त्मानुवर्तन्ते मनुष्याः सर्वशः उत्सीदेयुर्ये लोकाः न तुल्यं कर्म चेदहं शङ्करस्य च कर्ता स्याम् उपमान्यामि मां प्रजाः सक्तः कर्मण्य विद्वांसो यथा कुर्वन्ति भारत कुर्यात् विद्वांसदा सक्ता चिकीर्षं लोकसङ्ग्रहं न बुद्धिभेदं जनयेत् ज्ञानं कर्म संज्ञिनां जोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरन् वित्तु महाबाहो गुणकर्म विभागयोः गुणागुणेषु वर्तन्त इति मत्वा न सज्जते प्रकृते गुणसम्मूढा सज्जन्ते गुणकर्मसु ताननुसृतियो मन्दान् कृत्स्नभिन्न विचारेत् मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा निरासी निर्ममो भूत्वा ये मे मतमिदं नित्यमनुतिष्ठन्ति मानवाः श्रद्धावन्तो न सूयन्तो मुच्यन्ते देवि कर्मणि ये तदभ्यसूयन्तो नानुतिष्ठन्ति मे मतं सर्वज्ञानविमूढास्तान् निर्विनष्टानचेतसः सदृशं चेष्टते स्वस्य प्रकृते ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रहं किं करिष्यति इन्द्रियसेन्द्रियस्य रागद्वेषौ व्यवस्थितौ अयोनिवसनागच्छेतौ श्रेयं स्वधर्मो विगुणः परधर्मात् स्वनिष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावहः अर्जुन उवाच अथ केन प्रयुक्तोऽयं पापं चरति पुरुषः अनित्य
विद्येन विहवैरिणं धूमेन व्रियते वह्निर्यथा तत्सोमरेण च यतोल्बेनावृतो गर्भः आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय पुष्पलेन इंद्रियाणि मनोबुद्धिरधिष्ठानमुच्यते एतैर्विमोहयत्येष ज्ञानमावृत्य देहिनं तस्मात् त्वमिन्द्रियाण्यादौ नियम्य परतरः इंद्रियाणि पराण्याहुरिन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिर्यो बुद्धेः परतस्तु सः एवं बुद्धेः परं बुद्ध्वा संसभ्यात्मानमात्मना जहि शत्रुं महाबाहो कामरूपं दुरासदम् इति श्रीमद्भगवते योगं प्रोक्तवानहमव्ययम् विवस्वान्मनवे प्राह मधुरिक्षाकवे ब्रवीत् एवं परम्परा प्राप्ता विमं राजर्षयो विदुः सकाये नमः योगो नरसहरन्तः स एवायं मया तेद्या योगः प्रोक्तः पुरातनः भक्तोऽसि मे सखा चेति रहस्यं वेतदुत्तमम् अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतद्विजानीयं त्वमादौ प्रोक्तवानिति श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्याहं वेद सर्वाणि न त्वं वेत्त परन्तप अजोऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यमायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय सम्भवामि युगे युगे जन्म कर्म च मे दिव्यम् एवं योगेति तत्परः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन वीतरागभयक्रोधा मन्मया मामुपाश्रिताः बहवो ज्ञानतपसा भूता मद्भावमागताः ये यदा मां प्रपद्यन्ते तां सदैव भजाम्यहं मम भक्तानुवर्तन्ते मनुष्याः पार्थ सर्वशः कर्मणां सिद्धिं यजन्त्यैव देवताः क्षिप्रमिमांसे लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यं मया स्पष्टं गुणकर्मविभागशः तस्य कर्तारमपि मां युज्यकर्तारमव्ययं न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा इति मां योऽभिजानाति कर्मभिर्न स बध्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वैः पूर्वतरं कृतं किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः प्रत्येकर्म प्रवक्ष्यामि यज्ञात्वा मोक्ष्यसे स्वात् कर्मणो ह्यप्योक्तव्यं बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः कर्मण्यकर्मयः पश्येत कर्मणि च कर्मयः स बुद्धिमान् मनुष्येषु स युक्तः कृष्णकर्मकृत् यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणां तमोगुणनिहितं बुधाः कर्मफलासङ्गं नित्यतृप्तो निराश्रयः कर्मण्यपि प्रवृत्तोऽपि नैव किञ्चित् करोति सः निराशीर्यतचित्तात्मा व्यर्थसर्वपरिग्रहः शरीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् यदृच्छालाभसन्तुष्टो बन्ध्वातीतो विमत्सरः समसिद्धावसिद्धो च कृत्वापि न निबध्यते यतसङ्गस्य मुक्तस्य ज्ञानावसिद्धो
ब्रह्म समग्रं प्रलीयते ब्रह्मार्पणं ब्रह्म हविर्ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्म कर्म समाधिना दैवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्मज्ञावपरे यज्ञं यज्ञो नैवोपजुह्यति शब्दादीर्घान्या इन्द्रियाणेषु जुह्यति सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगाग्नौ जुह्वति ज्ञानदीपिते यज्ञस्तपोयज्ञ योगयज्ञ सदा परे स्वाध्यायज्ञश्च यतयः संस्थितव्रताः अपाने योगरे प्राणं प्राणे पानं तथा परे प्राणापानगति रुद्ध्वा प्राणायामपरायणाः अपरे नियताहारः प्राणान् प्राणेषु जुह्वति सर्वेऽप्येते यज्ञविदो यज्ञक्षपितकल्मषः यज्ञशिष्टामृतभुजो यान्ति ब्रह्म सनातनं नायं लोकस्य यज्ञस्य कुतोऽन्यः कुरु सत्तमा एवं बहुविधा यज्ञा वितता ब्रह्मणो मुखे कर्मजान् विद्धितां सर्वान् एवं ज्ञात्वा विमोक्षसे श्रेयान् द्रव्यमयान् यज्ञा ज्ञानयज्ञः परं तपः सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते तद्विद्धि प्रणिपातेन परिलक्ष्येन सेवया उपदेशन्ति ते ज्ञानं ज्ञानिनः सत्त्वदर्शिनः यज्ञात्वान पुनर्मोहमेवं यास्यसि पाण्डव येन भूयान्नशेषेण लक्ष्यस्यात्मनोमयि अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्रवेणैव रुजिनं संतरिष्यसि यदैनांसि समिद्धोऽग्नि भस्मसात् कुरुतेऽर्जुन ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तदा न हि ज्ञानेन सद्वृतं भवेत्तन्यः विद्यते तत्त्वयोगसंसिद्धा कालेनात्मनि विदधति श्रद्धावान् लभते ज्ञानं तत्परसंयतेन्द्रियः ज्ञानं लब्ध्वा परं शान्तिं अचिरेणाधिगच्छति अज्ञाता श्रद्धदानश्च संशयात्मा विनश्यति न्यायं लोकोत्तमपरमसंशयात्मनः योगसंन्यस्तकर्माणां ज्ञानसञ्छिन्नसंशयम् आत्मवन्तं कर्माणि निवर्तन्ति धनञ्जय तस्मादज्ञानसम्भूतं चित्तैनं संशयं योगम् आत्तिष्ठोतिष्ठति भारत इति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानयोगो नाम चतुर्थोऽध्यायः सर्वं श्रीकृष्णार्पणमस्तु। ॐ श्रीकृष्णपरब्रह्मणे नमः। श्रीमद्भगवद्गीता पञ्चमोऽध्यायः कर्मसन्न्यासयोगः। अर्जुन उवाच सन्न्यासं कर्मणां कृष्ण पुनर्योगं च संससि यच्चेयेतयोरेकं तन्मे ब्रूहि सुनिश्चितं। श्रीभगवानुवाच सन्न्यासः कर्मयोगश्च निःश्रेयसकरावुभौ तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते। ज्ञेयस्य नित्यसन्न्यासी यो न द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रप्यते। साङ्ख्ययोगौ पृथग्बालाः प्रवदन्ति न पण्डिताः एकमव्याकृतं सम्यक् उभयोर्विदन्ते फलम्। यत्साङ्ख्यैर्गम्यते स्थानं तद्योगैरपि गम्यते। एकं साङ्ख्यं च योगं च यः पश्यति न पश्यति। सन्न्यासस्तु महाबाहो दुःखमाप्तुमयो गतः। योगयुक्तो मुनिर्ब्रह्मा नचिरेणाधिगच्छति। योगयुक्तो विशुद्धात्मा विजितात्मा जिते
पश्यन् शृण्वन् सृजन् जिघ्रन् गच्छन् गच्छन् स्वसन् स्वसन् प्रलपन् विसृजन् गृह्णाति इन्द्रियाणि क्रियाद्येषु वर्तन्ते इति धारयन् ब्रह्मण्याधाय कर्माणि सर्वं त्यक्त्वा करोति यः लिप्यतेन स पापेन पद्मपत्रविवाम्भसा कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वात्मशुद्धये युक्तः कर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम् अयुक्तः कामकारेण फले सक्तो निबध्यते सर्वकर्माणि मनसा सन्न्यस्यास्ते सुखं वसि नवद्वारे पुरे देहि नैव कुर्वन् न कारयन् न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते नारते कस्यचित् पापं न चैव सुकृतं विभुः अज्ञानेनावृतं ज्ञानं तेन मुह्यति जन्तवः ज्ञानेन तु तदज्ञानं येषां नासितमात्मनः तेषामादित्यवत् ज्ञानं प्रकाशयति तत्परं सद्बुद्धयस्तदात्मानः सन्निष्ठा सत्परायणः गच्छन्त्य पुनरावृत्तिं ज्ञाननिर्धूतकल्मषाः सम्पन्ने ब्राह्मणे गविहस्तिनि सुनिचैतसुपातेन पण्डिता समदर्शिनः यैव तैर्जितः सर्गो येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः न प्रमुच्येत् प्रियं प्राप्य नो द्विजेत् प्राप्य न प्रियं स्थिरबुद्धिरसम्मूढो ब्रह्मविद् ब्रह्मणि स्थितः भाग्यसर्वशेषसक्तात्मा विन्दत्यात्मनि यत्सुखं सर्वन्मयोगयुक्तात्मा सुखमक्षयमश्नुते योगी संसर्जया भोगः दुःखयोनयेवले आद्यमतबन्धमोपेय नतेषु रमते हृदः शक्नोति दैव यशोरं प्राप्स्यते विमोचनात् कामक्रोधोद्भवैरेकं संयुक्तः सुखी नरः योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति रमन्ते ब्रह्मनिर्वाणं हृदयक्षेण कल्मषाः सर्वभूतयुक्तानां यतीनां यतचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनां स्पर्शं कृत्वा बहिर्बाह्यं चक्षुषेवान्तरे भ्रुवोः प्राणापानो कृत्वा नासाभ्यन्तरचारिणौ यतेन्द्रियमनोबुद्धिर्मुनिर्मोक्षपरायणः विरते च यक्रोधाय सदा मुक्त एव सः भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमुच्यति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्या